ఓం గురుభ్యో నమః. సూర్యోపనిషత్తు. ఓం భద్రం కన్నేభిః శృణుయామ దేవాః, భద్రం పశ్యేమాక్షభిర్యజిత్రాః, స్థిరైరంగైస్తుష్टुवांस्तनूभिः व्यसेम देवहितं यदायुः. स्वस्ति न इन्द्रो वृद्धश्रवाः, स्वस्ति न पूषा विश्ववेदाः, स्वस्ति न साक्षो अरिष्टनेमिः, स्वस्ति नो बृहस्पतिर्दधातु. ओम शांति शांति शांतिः. ओम अथ सूर्याधर्वाङ्गिरसं व्याख्यास्यामः. ब्रह्मा ऋषिः, गायत्री छन्दः, आदित्यो देवता, हंसस्नोहमग्नि नारायणयुक्तं बीजं, हृल्लेखा शक्तिः, वियदादिसर्ग संयुक्तं कीलकं, चतुर्विध पुरुषार्थ सिद्ध्यर्थे जपे विनियोगः. ध्यानं षट्स्वरारूढेन बीजे षडङ्गं रक्ताम्बुजसंस्थितं, सप्तास्वरदिनं हिरण्यवर्णं चतुर्भुजं, पद्मद्वयाभयवरदहस्तं, कालचक्रप्रणेतारं श्रीसूर्यनारायणं. य एवं वेद स वै ब्राह्मणः. ॐ भूर्भुवस्सुवः तत्सवितुर्वरेण्यं, भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्. सूर्य आत्मा जगतसष्टुषस्त, सूर्याद्वै कल्विमानि भूतानि जायन्ते. सूर्याद्यज्ञ पर्जन्यो अन्नमात्मा. नमस्ते आदित्य त्वमेव प्रत्यक्षं कर्म कर्तासि, त्वमेव प्रत्यक्षं ब्रह्मासि, त्वमेव प्रत्यक्षं विष्णुरसि, त्वमेव प्रत्यक्षं रुद्रोऽसि, त्वमेव प्रत्यक्षं ऋगसि, त्वमेव प्रत्यक्षं यजुरसि, त्वमेव प्रत्यक्षं सामासि, त्वमेव प्रत्यक्षम् अदर्वासि, त्वमेव सर्वं छन्दोसि. आदित्याद्यायुर्जायते, आदित्याद्भूमिर्जायते, आदित्यादापो जायन्ते, आदित्याज्योतिर्जायते, आदित्याद्योमदिशो जायन्ते, आदित्यादेवा जायन्ते, आदित्याद्वेदा जायन्ते. आदित्यो वा एष एतन्मण्डलं तपति, असवादित्यो ब्रह्मा. आदित्योऽन्तःकरण मनोबुद्धि चित्ताहङ्काराः, आदित्यो वै व्यानसमान उदानपानः प्राणः. आदित्यो वै श्रोत्रत्वचक्षुरसनाघ्राणाः, आदित्यो वै वाक्पाणि
पादपायुपस्थाः आदित्यो वै स्पर्शशब्दरूपरसगन्धाः आदित्यो वै वचनदानगमनविसर्गानन्दाः आनन्दमयो विज्ञानमयगण आदित्यः नमो मित्राय भावने मृत्योर्मा पाहि भ्राजिष्णवे विश्वहेतवे नमः सूर्याद्भवन्ति भूतानि सूर्येण पालितानि तु सूर्ये लयं प्राप्नुवन्ति यः सूर्यसोऽहमेव च चक्षुर्नो देवः सविता चक्षुर्न उत पर्वतः चक्षुर्धाता ददातु नः आदित्याय विद्महे सहस्रकिरणाय धीमहि तन्नो सूर्य प्रचोदयात् सविता पश्चात्तात् सविता पुरस्तात् सवितोत्तरत्तात् सविता धरत्तात् सविता नः सुवतु सर्वतातिगिं सविता नो रासतां दीर्घमायुः ओमित्येकाक्षरं ब्रह्मा गृणुरिति द्वे अक्षरे सूर्य इत्यक्षरद्वयम् आदित्य इति त्रीण्यक्षराणि एकस्यैव सूर्यस्य अष्टाक्षरो मनुः ॐ गृणि सूर्य आदित्यः ॐ गृणि सूर्य आदित्यः ॐ गृणि सूर्य आदित्यः यः सदा अहरहर्जपति स वै ब्राह्मणो भवति स वै ब्राह्मणो भवति सूर्याभिमुखो जप्त्वा महाव्याधिभयात् प्रमुच्यते अलक्ष्मीर्नश्यति अभक्ष्यभक्षणात् पूतो भवति अगम्यागमनात् पूतो भवति पतितसङ्घभाषणात् पूतो भवति असत्यसम्भाषणात् पूतो भवति मध्याह्ने सूर्याभिमुखपठेत् सद्योत्पन्नपञ्च महापातकात् प्रमुच्यते सैषा सावित्री विद्या न किञ्चिदपि न कस्मैचित् प्रशंसयेत् य एवं महाभागः प्रातः पठति स भाग्यवान् जायते पशून् विन्दति वेदार्थं लभते त्रिकालमेतज्जप्त्वा क्रतुशतफलम् अवाप्नोति हस्तादित्ये जपति स महामृत्युं तरति सः महामृत्युं तरति य एवं वेद इत्युपनिषत् ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवांस्तनूभिः व्यसेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धस्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पति ददातु ॐ शान्ति शान्ति शान्तिः।